संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने लोट लकार के बारे में जानकारी प्राप्त की है। इस पाठ में लंग लकार के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं लोट्लकारस्य रूपाणि कानि, तेषां प्रयोगः कथम् इति च ज्ञातवन्तः। अस्मिन् अवसरे एकं नूतनम् अंशं जानीमः। श्रीराम अत्र आगच्छतु। एतत् जलं पिबतु। पर्याप्तम्? श्रीरामः जलम् अपिबत्। श्रीरामः किम् अकरोत्? श्रीरामः जलम् अपिबत्। समीचीनं, गच्छतु। गणेश आगच्छतु। अत्र किमस्ति पठतु। रमेशः गीतं गायति। ओ, रमेशः गीतं गायति वाक्यमस्ति। गणेशः वाक्यम् अपठत्। गणेशः किम् अकरोत्? गणेशः वाक्यम् अपठत्। समीचीनं। गणेश तदेव वाक्यं लिखतु। तदेव वाक्यं लिखतु। गणेशः लिखति। गच्छतु। गणेशः वाक्यम् अलिखत्। गणेशः किम् अकरोत्? गणेशः वाक्यम् अलिखत्। समीचीनम्। ओ, सः अगच्छत्। गणेशः किम् अकरोत्? सः अगच्छत्। अगच्छत्। अत्र परिशीलयन्तु। अपिबत्, अपठत्, अलिखत्, अगच्छत् एतानि रूपाणि लङ् लकारस्य रूपाणि। लङ् लकारस्य रूपेषु धातोः पूर्वम् अकारः श्रूयते। अपठत, अलिखत, अवदत आदि लंग लकार का रूप है। भूतकाल का अर्थ में लंग लकार का प्रयोग किया जाता है। लंग लकार में धातु के पूर्व में अ जोड़ा जाता है, जैसे अपठत, अलिखत, अवदत। अहम् इदानीम् एकस्य धातोः सर्वाणि रूपाणि लिखामि। पठ धातोः रूपाणि लिखामि। इदानीं भवन्तः एतानि रूपाणि पठन्तु। यथा पूर्वम् उक्तं, सर्वेषु रूपेषु अकारः आरम्भे दृश्यते। एवं प्रायः कानिचन धातुरूपाणि समानानि भवन्ति। यथा अपठत् अस्ति तद्वत् अगच्छत्, अलिखत्, अपिबत्, अखादत्, अमिलत्, अस्मरत्, अक्षालयत् एवं रूपाणि समानानि भवन्ति।
अर्चकः मन्त्रम् अपठत् वयं विचारान् अपठाम त्वं श्लोकम् अपठः एवं लङ्लकारस्य पठधातोः भिन्नानि रूपाणि उपयुज्य भवन्तः वाक्यानि वदन्तु। वदन्ति वा? अस्तु। वदतु। ह्यः गोविन्दः रामायणम् अपठत्। उत्तमम्। तौ बालकौ श्लोकम् अपठताम्। ते संस्कृतम् अपठन्। त्वं पत्रिकाम् अपठः। समीचीनम्। अहं वेदम् अपठम्। युवा व्याकरणम् अपठतम्। समीचीनम्। ह्यः वयं पुराणम् अपठाम। उत्तमम्। आवां भगवद्गीताम् अपठाव। समीचीनम्। अन्यस्य एकस्य धातोः रूपाणि परिशीलयामः। अन्यस्य एकस्य धातोः रूपाणि उपयुज्य वाक्यानि वदामः। तन्निमित्तम् अन्यविध अभ्यासः अस्ति। अत्र रूपाणि सन्ति, अधः वाक्यानि सन्ति। भवन्तः उचितानि रूपाणि उपयुज्य वाक्यानि वदन्तु। ते विद्यालयं वदन्तु। समीचीनम्। समीचीनम्। एषः प्रश्नः न वा? अतः सम्यक् प्रश्नरूपेण एव वदन्तु। किं त्वमपि ह्यः कुत्रचित्? भवन्तौ द्वौ वदताम्। किं त्वमपि ह्यः कुत्रचित् अगच्छः? अहं कुत्रचिदपि न। भवान् वदतु। अहं कुत्रचिदपि न अगच्छम्। युवां देहलीं। भवान् वदतु। युवां देहलीम् अगच्छतम्। आवां स्नानाय नदीम्। आवां स्नानाय नदीम् अगच्छाव। समीचीनम्। वयं यात्रार्थं। भवान् वदतु। वयं यात्रार्थम् अगच्छाम। उत्तमम्। भवन्तः सम्यक् वाक्यानि उक्तवन्तः। लंग लकार रूपों का वाक्य में कैसे प्रयोग करना यह भी आपने जान लिया। इदानीम् अन्यमेकम् अभ्यासं कुर्मः। अत्र काचित् कथा अस्ति। कथायां लट्लकारस्य रूपाणि प्रयुक्तानि सन्ति। भवन्तः लङ्लकाररूपाणि प्रयुज्य एतां कथां पुनः वदन्तु। यथा एकः काकः अस्ति। वदन्तु। यथा एकः काकः अस्ति। एकः काकः आसीत्। सः तृषितः भवति। समीचीनम्। सः जलस्य अन्वेषणं करोति। सर्वत्र पश्यति। कुत्रापि जलमेव न अस्ति। सः सर्वत्र भ्रमति। सुदूरं गच्छति। एकं घटं पश्यति। जलं पातुं न शक्नोति। अशक्नोत्। पुनः वदन्तु। सः एकम् उपायं चिन्तयति।
शिलाखण्डान् आनयति आनयत् वदन्तु घटे स्थापयति जलम् उपरि आगच्छति काकस्य आनन्दः भवति सः सन्तोषेण जलं पिबति स्वनीडं गच्छति सुखेन जीवनं यापयति समीचीनम्। इस कथा में जहाँ लट लकार रूपों का प्रयोग किया गया था, वहाँ लंग लकार रूपों का प्रयोग करके वाक्य रचना में परिवर्तन किया गया है। इदानीम् अन्यमेकम् अभ्यासं कुर्मः। तत्र एकस्य धातोः रूपाणि न, भिन्न भिन्न धातूनां रूपाणि अपि प्रयोक्तुं शक्यते। अत्र कश्चन अभ्यासः अस्ति। क्रियापदं न लिखितम् अस्ति, अत्र रिक्तं स्थानम् अस्ति। भवन्तः यस्य कस्यचिदपि धातोः लङ्लकाररूपाणि उपयुज्य एतानि वाक्यानि पुनर्वदन्तु, किन्तु सार्थकं वाक्यं भवेत्। यथा भवती कुत्र अतिष्ठत्, भवती कुत्र अवदत् इत्यादीनि वाक्यानि। भवान् वदतु। भवती कुत्र अपृच्छत्। समीचीनम्। भवती कुत्र अपतत्। भवती कुत्र स्थापयत्। समीचीनम्। भवती कुत्र अस्मरत्। भवती कुत्र अपृच्छत्। पुनः एकं वाक्यं वदतु। भवती कुत्र अश्रुणोत्। उत्तमम्। भवती कुत्र अलिखत्। पुनः वदतु। भवती कुत्र अलिखत्। भवती कुत्र अलिखत्। वदतु। भवती कुत्र अलिखत्। भवती कुत्र अगच्छत्। उत्तमम्। भवती कुत्र अपठत्। समीचीनम्। भवती कुत्र अपश्यत्। भवती कुत्र अखादत्। भवती कुत्र अखादत्। भवती कुत्र अखादत्। भवती कुत्र अक्रीडत्। भवती कुत्र क्रीडत्। त्वं कदा। त्वं कदा क्रीडा। समीचीनम्। त्वं कदा अलिखः। त्वं कदा अपश्यः। उत्तमम्। बालकाः किमर्थं पुस्तकं। भवान् वदतु। बालकाः किमर्थं पुस्तकम् अपठन्। अपठन्। पुनः वदतु। बालकाः किमर्थं पुस्तकम् अपठन्। उत्तमम्। बालकाः किमर्थं पुस्तकम् अपश्यन्। बालकाः किमर्थं पुस्तकम् अस्थापयत्। अस्थापयन्। बालकाः किमर्थं पुस्तकम् अस्थापयन्। यूयं कुतः। यूयं कुतः अगच्छत। समीचीनम्। यूयं कुतः अपतत। यूयं कुतः अपश्यत। पुनरपि वदतु। यूयं कुतः अपश्यत। समीचीनम्। भवन्तौ कथं। भवान् वदतु। भवन्तौ कथम् अस्मरताम्। समीचीनम्। भवन्तौ कथम् अगच्छताम्। भवन्तौ कथम् अमिलताम्। समीचीनम्।
त्वं केन सह त्वं केन सह अगच्छः त्वं केन सह अपिबः त्वं केन सह क्रीडः भवन्तः किं वदतु भवन्तः किम् अवदन् आवां कदा आगच्छाव आवां कदा अपिबाव एवं वाक्यानि भवन्ति। तथैव ते कति फलानि अखादन् ते कति फलानि अक्रीणन् ताः वृद्धाः अगच्छन् वा ताः वृद्धाः अपतन् वा ताः वृद्धाः अवदन् वा इत्यादि क्रमेण भिन्न भिन्न अभ्यासान् कर्तुं शक्नुमः। समीचीनम्। एतेन क्रमेण बहूनि वाक्यानि वक्तुं शक्यन्ते। केषाञ्चित् धातूनां रूपाणि किञ्चित् विशिष्टानि भवन्ति भिन्नानि च भवन्ति। यथा अजानात् अशृणोत् अकरोत् अददात्। अहं कानिचन उदाहरणानि वदामि। एतादृशानां प्रयोगे किञ्चित् जागरूकता अपेक्षिता। यथा त्वं कार्यम् अकरोः ते विषयम् अशृण्वन् सः सङ्गीतम् अजानात् धनिकः दानम् अददात्। एवं भवन्तः इदानीम् एतादृशधातूनां प्रयोगं कृत्वा कानिचन वाक्यानि वदन्तु। अहं ध्यानम् अकरवम् सः शिक्षकः पुस्तकम् अददात् उत्तमम्। सः नाट्यं कर्तुम् अशक्नोत् मित्राणि वस्त्रम् अक्रीणन् उत्तमम्। सः दण्डम् अगृह्णात् यूयं गीतम् अशृणुत अहम् एकैकम् उद्दिश्य एकम् एकं वाक्यं वदामि। सः पुरुषपरिवर्तनं कृत्वा तद् वाक्यं वदतु। त्वं पाठम् अपठः अहं पाठम् अपठम् उत्तमम्। त्वं ध्यानम् अकरोः अहं ध्यानम् अकरवम् उत्तमम्। त्वं सङ्गीतम् अशृणोः अहं सङ्गीतम् अशृणवम् कृ श्रु ज्ञ आदि धातुओं के लंग लकार रूप में थोड़ा सा विशेष है। अभी तक आप वह भी जान लिया होगा। कीटोऽपि सुमनः संगात् आरोहति सतां शिरः कीटोऽपि सुमनः संगात् आरोहति सतां शिरः अश्मापि याति देवत्वम् अश्मापि याति देवत्वम् महद्भिः सुप्रतिष्ठितः महद्भिः सुप्रतिष्ठितः कीटोऽपि सुमनः संगात् आरोहति सतां शिरः
भस्मापि याति देवत्वम् महद्भिः सुप्रतिष्ठितः महद्भिः सुप्रतिष्ठितः। अस्मिन् सुभाषिते सत्सङ्गस्य महिमा वर्णितः अस्ति। एकः सामान्यकीटः पुष्पस्य उपरि उपविशति। कोऽपि जनः तदेव पुष्पं देवस्य शिरसि आरोपयति। सामान्यकीटः पुष्पस्य सङ्गात् देवस्य शिरः आरोहति। एवमेव अर्चकस्य प्रभावेण शिला भवति शङ्करः इति उक्तिः प्रसिद्धा अस्ति। तद्वत् गिरौ पतितां शिलां स्वीकृत्य प्रभावी जनः मूर्तिं कृत्वा देवमन्दिरे प्रतिष्ठापयति। सामान्यः जनः तां शिलां देवः इति भावयति, पूजयति अपि। एवं महापुरुषसङ्गात् सामान्यशिला अपि देवत्वं प्राप्नोति। सत्संगस्य फलम् अद्भुतं खलु। इस सुभाषित में सत्संग का विशेष लाभ वर्णित किया गया है। कीट क्षुद्र होते हुए भी फूल के साथ रहने से सत्पुरुषों का या भगवान का सिर चढ़ता है। महात्माओं से प्रतिष्ठापित किया गया पत्थर भी भगवान का रूप प्राप्त करता है। कस्मिंश्चित् ग्रामे कश्चन धनिकः आसीत्। सः भगवद्भक्तः आसीत्। तस्य मनसि एकः देवालयः निर्मातव्यः इति इच्छा उत्पन्ना। अतः सः स्वगुरोः समीपं गतवान्। स्वीयम् अभिलाषं निवेदितवान्। तदा गुरुः पृष्टवान्, भोः कति जनेभ्यः कियन्ति रूप्यकाणि भवता सङ्गृहीतानि देवालयनिर्माणार्थम् इति। तदा धनिकः उक्तवान्, मम अन्यस्मात् धनसङ्ग्रहणस्य आवश्यकता नास्ति, यतः अहम् एकः एव कोटिरूप्यकाणि व्ययीकृत्य देवालयं निर्मातुं शक्नोमि इति। तदा गुरुः उक्तवान्, एतत् समीचीनं न। भवान् रामं जानाति एव। श्रीरामः साक्षात् विष्णोः अवतारभूतः। स्वयं एकः एव राक्षसकुलं संहर्तुं सामर्थ्यम् आसीत् तस्य। तथापि सः वानराणां सङ्घटनं कृतवान्। तत्पश्चात् रावणस्य संहारं कृतवान्। एवमेव यत्किमपि महत्कार्यं साधनीयं चेत् बहूनां भागः यथा स्यात् तथा करणीयं। पुण्यस्य फलमपि यथा बहुभिः प्राप्येत तथा चिन्तनीयम्। अन्यथा अहम् एकः एव एतत् सर्वं कृतवान् इति अहंभावः उद्भवेत्। एकैकस्यापि मनसि एतत् मदीयं कार्यम् इति भावः भवेत्। गुरोः वचनं श्रुत्वा धनिकः सम्भूय कार्यकरणस्य महत्त्वम् अवगतवान्। तदनन्तरं सः जातिभेदं विना उच्चनीचभावं विना एकैकस्मादपि गृहात् धनं सङ्गृहीतवान्। तेन धनेन उत्तमदेवालयस्य निर्माणं कृतवान्। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।